हरिः ओम्। संस्कृतानुरागिणः सहृदयाः भारतीयवैदिकपरम्परायाः संरक्षणार्थं संवर्धनार्थं अनुवर्तनार्थं च अत्र मया कश्चन चिक्रोडप्रयासः क्रियमाणः वर्तते। जनेषु विद्यमानस्य विज्ञानस्य अर्थात् विशिष्टज्ञानस्य प्रकाशनार्थं प्रदीपनार्थं वा प्रश्नाः सन्ति। अत्र एतस्य विप्रप्रश्नाः इति संक्षिप्तनाम दत्तं मया। अत्र 20 प्रश्नाः सन्ति। प्रत्येकं प्रश्नस्य उत्तरं चिन्तयितुं 20 क्षणात्मकः 20 सेकेण्ड्स् कालः वर्तते। साहाय्यार्थं अ इ उ ऋ इति 4 विकल्पाः अपि भवन्ति। यदा प्रश्नाः आगच्छन्ति तदा विकल्पाः अपि आगच्छन्ति। भवन्तः समीचीनं विकल्पं चित्वा एकस्मिन् पत्रे पुस्तके वा लिखन्तु। अनन्तरम् उत्तरमपि परिशीलयन्तु। अन्ते युष्माभिः कति साधूत्तराणि दत्तानि इति प्रतिस्पन्दमञ्जूषायाम् अवश्यं लिखन्तु। कुतो विलम्बः? शुभमस्तु। विप्रप्रश्नाः अर्थात् विज्ञानप्रदीपकप्रश्नाः। 4थः भागः। उत्तराणि लेखितुं सिद्धाः भवन्तु। अत्र अस्ति प्रथमः प्रश्नः। कृष्णद्वैपायनः इति कस्य नाम? चिन्तनार्थं 20 क्षणात्मकः समयावकाशः भवति। आरब्धः। अत्र 4 विकल्पाः अपि सन्ति। अ वेदव्यासस्य, इ पराशरस्य, उ वासुदेवस्य, ऋ अर्जुनस्य। कृष्णद्वैपायनः इति कस्य नाम आसीत्? सम्यक् चिन्तयन्तु। उत्तरं लिखित्वा सिद्धाः भवन्तु। चिन्तनसमयः अभवत्। पश्यामः साधूत्तरम्। अ वेदव्यासस्य नाम कृष्णद्वैपायनः इति आसीत्। सः कृष्णवर्णीयः आसीत्। पुनश्च तस्य जन्म यमुनानदीद्वीपे अभवत्। अतः कृष्णद्वैपायनः इति सार्थकं नाम वेदव्यासस्य। अस्तु, द्वितीयं प्रश्नं पश्यामः। अत्र अस्ति पाण्डुराजस्य द्वितीया पत्नी का? अस्तु, अत्र समयः आगतः अस्ति। चिन्तनार्थं 20 क्षणात्मकः कालः। 4 विकल्पाः सन्ति। चिन्वन्तु। अ सुदेष्णा, इ गान्धारी, उ माद्रिः, ऋ कुन्ती। पाण्डुराजस्य द्वितीया पत्नी का? चिन्तनसमयः अभवत्। इदानीम् उत्तरं पश्यामः। उ माद्रिः साधु उत्तरमस्ति। अभिनन्दनानि ये लिखितवन्तः। अस्तु, तृतीयं प्रश्नं पश्यामः। अत्र सत्यं शिवं सुन्दरम् इति ध्येयवाक्यं मोटो इति वदामः खलु, कस्य भवति? अस्तु, चिन्तनार्थं समयः आरब्धः। अत्र 4 विकल्पाः सन्ति। अ दूरवाणी, इ भारतसर्वकारः, उ आकाशवाणी, ऋ दूरदर्शनम्। ध्येयवाक्यं सत्यं शिवं सुन्दरम्। चिन्तनं कुर्वन्तु। अस्तु, चिन्तनसमयः समाप्तः अस्ति। इदानीम् उत्तरं पश्यामः। ऋ दूरदर्शनस्य मोटो अथवा ध्येयवाक्यमस्ति सत्यं शिवं सुन्दरम् इति। अस्तु, 4थः प्रश्नः अत्र अस्ति। गायत्री मन्त्रस्य द्रष्टा ऋषिः कः? समयः आरब्धः। चिन्तयितुम्। अ वसिष्ठः, इ भरद्वाजः, उ विश्वामित्रः, ऋ वेदव्यासः। गायत्री मन्त्रस्य द्रष्टा ऋषिः कः इति प्रश्नः। 4 विकल्पाः सन्ति। 20 क्षणात्मकः कालः चिन्तनार्थम्। सः समयः अभवत्। इदानीम् उत्तरं द्रष्टुं सिद्धाः भवन्तु। साधु उत्तरमस्ति उ विश्वामित्रः। गायत्री मन्त्रस्य
जपं वयं कुर्मः तस्मिन् समये विश्वामित्र ऋषिः गायत्री छन्दः सविता देवता इति आरम्भं कुर्मः। अभिनन्दनानि ये साधूत्तरम् अलिखन्। अस्तु, पञ्चमं प्रश्नं पश्यामः। किम् अत्र अस्ति? पञ्चमः प्रश्नः, अत्र समूहेतरं पदं किमस्ति? किं पदं समूहे न अन्तर्भवति? विजातीयं पदं किमस्ति? पश्यामः। अत्र चत्वारः विकल्पाः सन्ति। अ आम्नायः, इ निगमः, उ श्रुतिः, ऋ आगमः। किं पदम् अत्र समूहे न भवेत्? चिन्तयन्तु, उत्तरं लिखित्वा सिद्धाः भवन्तु। समयः अभवत्, उत्तरं लिखितवन्तः इति भावयामि। पश्यामः किमस्ति साधूत्तरमिति। ओ ऋ आगमः। अत्र आम्नायः, निगमः, श्रुतिः एतानि त्रीणि पदानि समानार्थकपदानि वेदः इति शब्दस्य समानार्थकपदानि। आगमः न भवति, अतः समूहेतरपदम् आगमः इति सम्यक् चिन्तितं युष्माभिः प्रायः। पश्यामः अग्रिमः षष्ठः प्रश्नः अत्र अस्ति। क्रौञ्चघटना सन्दर्भे अथवा क्रौञ्चघटना समये वाल्मीकिना साकं कः आसीत्? प्रश्नः। इदानीम् अत्र चत्वारः विकल्पाः सन्ति। चिन्तयन्तु, साधु उत्तरं लिखन्तु। अ नारदः, इ ब्रह्मा, उ रामः, ऋ भरद्वाजः। किं भवेत् साधु उत्तरं? वाल्मीकिना साकं कः आसीत्? युष्माकं चिन्तनसमयः अतीतः अस्ति। पश्यामः किमस्ति साधु उत्तरमिति। ऋ भरद्वाजः। भरद्वाजः इति शिष्यः वाल्मीकिना साकं गतवान् नदीतीरे, तमसा नदीतीरे। तत्र क्रौञ्चघटना यत्र अभवत् तत्र वाल्मीकिना साकं भरद्वाजः इति शिष्यः आसीत्। अस्तु, अग्रिमः प्रश्नः अत्र अस्ति। वृत्रासुरस्य नाशकः अथवा हन्ता कः? चिन्तयन्तु, अत्र विकल्पाः अपि सन्ति। अ हरिः, इ शक्रः, उ हरः, ऋ कार्तिकेयः। किं भवेत् साधु उत्तरं? वृत्रासुरस्य नाशकः कः? सम्यक् चिन्तनं कुर्वन्तु, उत्तरं लिखन्तु, सिद्धाः भवन्तु। युष्माकं समयः अतीतः। इदानीम् अत्र पश्यन्तु साधु उत्तरं किमस्ति इति। ई शक्रः, सः एव वृत्रासुरस्य नाशकः। वज्रायुधेन वृत्रासुरं सः मारितवान्। अतः वृत्रहन्ता इति इन्द्रस्य शक्रस्य नाम अस्ति। अस्तु, अष्टमः प्रश्नः अत्र पुरतः आगतः अस्ति। पश्यन्तु, कः मुनिः वालिने शापं दत्तवान्? चिन्तनार्थं समयः आरब्धः। चिन्तयन्तु, अत्र चत्वारः विकल्पाः सन्ति। अ दुर्वासाः, इ विश्वामित्रः, उ मतङ्गः, ऋ जमदग्निः। एतेषु कः वालिने शापं दत्तवान्? शीघ्रं लिखन्तु। अस्तु, समयः अभवत्। पश्यामः, अत्र उत्तरं भवति उ मतङ्गमहर्षिः। मतङ्गमहर्षिः वालिने शापं दत्तवान् इति रामायणे अस्ति। पश्यामः, नवमः प्रश्नः अत्र आगच्छति। पश्यन्तु इदानीम्। अयोध्यानगरस्य निर्माता कः? सुलभः प्रश्नः अस्ति। अत्र समयः आरब्धः चिन्तयितुं। चत्वारः विकल्पाः सन्ति। अ दशरथः, इ मनुचक्रवर्ती, उ दिलीपः, ऋ रघुः। केवलं 20 क्षणात्मकः समयः अस्ति अयोध्यानगरस्य निर्माता कः इति उत्तरं लेखितुम्। ओहो, समयः अभवत्। अस्तु, पश्यन्तु, अत्र उत्तरं किमस्ति? साधु उत्तरमस्ति इ मनुचक्रवर्ती इति। सः एव अयोध्यानगरस्य निर्माता अस्ति। अभिनन्दनानि ये साधूत्तरं लिखितवन्तः। अस्तु, अत्र दशमः प्रश्नः आगतः अस्ति। पश्यन्तु, इच्छामरणरूपं वरं कः प्राप्तवान्? बहु सुलभः प्रश्नः।
चिन्तनार्थं समयः आरब्धः, चत्वारः विकल्पाः अपि आगताः। अ सञ्जयः, इ कृष्णः, उ विदुरः, ऋ भीष्मः। इच्छामरणरूपवरं कः प्राप्तवान्? बहवः जानन्ति उत्तरं, लिखन्तु, सिद्धाः भवन्तु। अस्तु, इदानीं पश्यामः साधु उत्तरम्। ऋ भीष्मः साधु उत्तरमस्ति। अभिनन्दनानि ये उत्तरं लिखितवन्तः, भवद्भ्यः सर्वेभ्यः अभिनन्दनानि। अस्तु, 11 प्रश्नः अत्र आगच्छति। अभिमन्योः पुत्रः कः? प्रश्नः अस्ति। समयः आरब्धः, 4 विकल्पाः अपि आगताः। अ परीक्षितः, इ भरतः, उ उत्तरः, ऋ तक्षकः। एतेषु अभिमन्योः पुत्रः कः? शीघ्रं शीघ्रं लिखित्वा सिद्धाः भवन्तु। उत्तरं पश्यामः। अस्तु, चिन्तनसमयः अभवत्। इदानीम् उत्तरं पश्यामः। साधु उत्तरमस्ति अपरीक्षितः। परीक्षितः भवति अभिमन्योः पुत्रः। अस्तु, 12 प्रश्नः युष्माकं पुरतः अस्ति। सः नाट्यशालायां कीचकम् अहनत्। सः कः? ओ, भवन्तः जानन्ति? अस्तु, चिन्तयन्तु। 20 क्षणात्मकः कालः। अत्र 4 विकल्पाः अपि सन्ति। अ बकासुरः, इ कृष्णः, उ भीमः, ऋ अर्जुनः। नाट्यशालायां कीचकं कः मारितवान्? उत्तरं सिद्धम् इति भावयामि। अस्तु, इदानीं पश्यामः अत्र किमस्ति साधु उत्तरमिति। उ भीमः इति साधु उत्तरं। सः कीचकम् अहनत्। अस्तु, 13 प्रश्नः आगच्छति अत्र। पश्यन्तु। यतो धर्मस्ततो जयः इति प्रसिद्धं वाक्यं कस्मिन् ग्रन्थे अस्ति? सर्वे जानन्त्येव। अस्तु, समयः आरब्धः चिन्तयितुं। 4 विकल्पाः आगताः। अ रघुवंशे, इ रामायणे, उ भागवते, ऋ महाभारते। यतो धर्मस्ततो जयः इति वाक्यं कस्मिन् ग्रन्थे अस्ति? बहु प्रसिद्धं वाक्यमस्ति। चिन्तयन्तु शीघ्रम्। उत्तरं लिखित्वा सिद्धाः भवन्तु। समयः अभवत्। पश्यामः साधु उत्तरं किं भवति इति। अत्र दर्शयति ऋ महाभारते इति। अभिनन्दनानि ये साधु उत्तरं लिखित्वा सिद्धाः सन्ति। अस्तु, 14 प्रश्नः अत्र आगतः अस्ति। रामायणोक्तः किष्किन्धा प्रदेशः अधुना कर्णाटकस्य कस्मिन् प्रदेशे अस्ति? पुनः एकवारं। रामायणोक्तः किष्किन्धा प्रदेशः अधुना कर्णाटकस्य कस्मिन् प्रदेशे अस्ति? चिन्तयन्तु। अत्र विकल्पाः अपि सन्ति, साहाय्यं स्वीकुर्वन्तु। अ कोलार, इ उडुपि, उ उत्तरकन्नड, ऋ बल्लारी। कस्मिन् प्रदेशे रामायणोक्तः किष्किन्धा प्रदेशः अस्ति? चिन्तयन्तु शीघ्रम्। समयः अभवत्। अस्तु, पश्यामः इदानीं साधूत्तरम्। ऋ बल्लारी इति साधु उत्तरमस्ति। सम्यक्। अस्तु, अग्रे गच्छामः। 15 प्रश्नः युष्माकं पुरतः। विजयनगरसाम्राज्यस्य स्थापनाकार्ये मार्गदर्शकः कः आसीत्? बहु प्रसिद्धः प्रश्नः, सुलभः प्रश्नः। सिद्धाः भवन्तु उत्तरं लेखितुम्। अत्र पश्यन्तु, 4 विकल्पाः सन्ति। अ विद्यारण्यः, इ हरिहरः, उ शङ्कराचार्यः, ऋ कृष्णदेवरायः। विजयनगरसाम्राज्यस्य स्थापनासमये मार्गदर्शकः कः आसीत्? ओ, समयः अभवत्। पश्यामः किं भवति अत्र समीचीनम् उत्तरम् इति। अविद्यारण्यः आसीत्। हरिहरबुक्कौ तेन साकम् आस्ताम् एषः मार्गदर्शनं कृतवान्, सन्यासी विद्यारण्यः। अस्तु, अग्रे गच्छामः। 16 प्रश्नः अस्ति। वृकोदरः इति प्रसिद्धः कः
बहु सुलभः प्रश्नः। चिन्तयन्तु यावत् शीघ्रम्। अ भीमः, इ घटोत्कचः, उ बकासुरः, ऋ युधिष्ठिरः, एतेषु कः वृकोदरः इति प्रसिद्धः अस्ति? मुखे मन्दहासः, सर्वेषां मुखे सुलभः प्रश्नः अस्ति। उत्तरं लिखित्वा सिद्धाः सन्ति जानामि। अस्तु पश्यामः। यथा युष्माभिः चिन्तितं तथा साधु अस्ति। अभीमः इति साधु उत्तरम्। अभिनन्दनानि। अग्रिमः प्रश्नः आगच्छति। अत्र अक्षराणि इतस्ततः सन्ति। अक्षराणि योजयित्वा समीचीनं सार्थकं पदं रचयन्तु। पुनः अक्षराणि इतस्ततः सन्ति, एतानि योजयित्वा सार्थकं पदं रचयन्तु। समयः आरब्धः अस्ति। अहं साहाय्यं कर्तुम् एकम् अंशं हिण्ट् अपि दास्यामि। पश्यामः। मण्डनमिश्रस्य पत्नी। आम्, इदानीं ज्ञातवन्तः। शीघ्रं लिखन्तु। अस्तु, समयः अभवत्। पश्यामः। उत्तरम् उभयभारती इति। मण्डनमिश्रस्य पत्नी आसीत्। एतेषाम् अक्षराणां योजनेन उभयभारती इति पदं सिद्धं भवति। अभिनन्दनानि ये उत्तरं लिखितवन्तः। अग्रिमः 18 प्रश्नः अत्र आगतः अस्ति। अत्रापि एवमेव कुर्वन्तु। योजयन्तु अक्षराणि, साधु शब्दं रचयन्तु। युष्माकं साहाय्यार्थम् एकम् अंशमत्र दर्शयामि। पश्यन्तु। शत्रुघ्नेन हतः राक्षसः एषः। अस्तु, इदानीं ज्ञातः इति भावयामि। शीघ्रं लिखित्वा सिद्धाः भवन्तु। समयः अतीतः भवति। समयः अभवत् चिन्तनार्थं, लेखनार्थमपि। पश्यन्तु, इदानीं साधु उत्तरं भवति लवणासुरः इति। एषः असुरः राक्षसः शत्रुघ्नेन मारितः अस्ति। 19 प्रश्नः युष्माकं पुरतः आगच्छति। सिद्धाः भवन्तु। शीघ्रं चिन्तयित्वा लेखितुम्। अत्र अक्षराणि इतस्ततः आगतानि, तानि योजयित्वा सार्थकं पदं रचयन्तु। समयः आरब्धः अस्ति चिन्तयितुम्। साहाय्यार्थम् एकम् अंशम् अहं सूचयामि, सूचनां दास्यामि। जनकस्य पत्तनं भवति। एतेषाम् अक्षराणां योजनेन यत् पदं भवति, जनकस्य पत्तनम्। इदानीम् उत्तरं लब्धम्। समयः अभवत्। पश्यामः। मिथिलानगरं। जनकस्य पत्तनमासीत् मिथिलानगरं। ये साधु उत्तरं लिखितवन्तः तेभ्यः हार्दम् अभिनन्दनानि। अस्तु, पुनः अन्तिमः एकः प्रश्नः आगतः। पश्यन्तु। अत्रापि समयः आरब्धः अस्ति। चिन्तनं कुर्वन्तु। बहु सुलभः। केवलं 5 अक्षराणि सन्ति। तानि इतस्ततः योजयित्वा समीचीनं पदं निर्मान्तु। साहाय्यं करिष्यामि। कार्तिकमासे अस्य स्मरणं भवति। कार्तिकमासे एतस्य स्मरणं भवति। शीघ्रं चिन्तनं भवेत्, लेखनमपि शीघ्रं भवेत्। समयः अभवत् युष्माकम्। अस्तु, अत्र आगतमस्ति उत्तरं नरकासुरः इति पदम्। ये सम्यक् उत्तराणि लिखितवन्तः तेभ्यः सर्वेभ्यः अपि हार्दम् अभिनन्दनानि। अस्माकं मन्त्रः सदापि भवतु। वदामि संस्कृतं, नमामि भारतं। धन्यवादः।